ॐ अधात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कन्नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपारिणं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणं उषस्कन्दसमारूढम् उमादेहार्दधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अधातो रुद्रस्नानार्चनाभिषेकविधिं या आख्यास्यामः। आहितेव तीर्थे स्नात्वा उदेत्य शुचिप्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेतां, कर्णयोरश्विनौ तिष्ठेतां, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवाशङ्करौ तिष्ठेतां, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निर्ज्वालामाला प्रवृतास्तिष्ठन्तु, सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु, मां रक्षन्तु, यजमानं रक्षन्तु, सकुटुम्बानां रक्षन्तु, सर्वान् महाजनानां रक्षन्तु। अग्निर्मे वासिश्रितः वागृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषितः सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे सदः आपो मे रेतसि स्थिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिताः शरीरगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले स्थितः बलगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्निस्थितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यौ स्थितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागातु पुनः प्राणः पुनराकूतमागातु वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः एवं यदा लिङ्गमङ्गानि सम्मृज्याम् अधैनं गन्धपुष्पधूपदीपनैवेद्यताम्बूलैरभ्यचितमात्मानं च प्रत्याराधयेतु। ॐ आराधितो मनुष्यैस्त्वं शुद्धैर्देवासुराधिभिः आराध्या भक्त्या त्वां मां गुरुहाण महेश्वरा आत्वा वहन्तु हरयसशेषश्वेतैरस्वैः सह केतुमद्भिः वाताजिरैर्बलवद्भिर्मनोजवैरायाहि शीघ्रं मम हव्याय शिर्वो ईशान सर्वविद्यानां सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ईशानमावाहयामि मण्डलान्तर्गतं हिरण्मयं भ्राजमाणपुषं सुशिस्मितं चण्डाधीरितमखण्डविग्रहं चिन्तयेन्मुनिसहस्रसेवितं
शङ्करस्य सरिताकथामृतं चन्द्रशेखरगुणानुकीर्तनं नीलकण्ठ तव पादसेवनं सम्भवन्तु मम जन्मजन्मनि स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु। ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोद यजुर्वेदः सामवेदो ह्यदर्वणः अङ्गशसहिताः सर्वे कलशां समाश्रिताः आकलशे एषु धावति पवित्रे परिशिच्यते उक्तैर्यज्ञेषु वर्धते। ॐ आपो वा इदगुं सर्वं विश्वाभूतान्यापप्राणा वा आपप्पस्व आपोर्णमपामपम् आपोर्णमापोर्णमापस्सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो युजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वराप। ॐ आपो वा इदगुं सर्वं विश्वाभूतान्यापप्राणा वा आपप्पस्व आपोर्णमापो मृतमापः सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवराप। ॐ गङ्गे च यमुने चैव गोदावरि सरस्वति नर्मदे सिन्धु कावेर्जलेऽस्मिन् सन्निधिं कुरु। कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याता पञ्चगङ्गा प्रकीर्तिताः आयान्तु देवपूजार्थं सकलदुरितक्षयकारकाः। ॐ कलशोदकेन पूजाद्रव्यान् सम्प्रोक्ष्य देवमात्मानं सम्प्रोक्ष्य ॐ त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु रत्नसिंहासनं समर्पयामि। वागर्धाव सम्पृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे शिवोमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। पाद्यं समर्पयामि भवे भवेनाति भवे भवस्व माम् अर्घ्यं समर्पयामि भवोद्भवाय नमः। आचमनीयं समर्पयामि वामदेवाय नमः। स्नानम् आपो इष्टामयो भुवस्तानवोर्जे ददातनां महेरणाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते अनः उशतीरिव मातरः तस्मा रङ्गमावो यस्य क्षयाय जन्वदाम् आपो जनयदाचनः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवाभाजश्च सङ्गते सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः। आप्यायस्वमधिन्तम सोम विश्वाभिरूतिभिः भवानः सप्रदस्तमः सन्तेपयागुंसि समुयन्तु वाजा संवृष्णयान्नभिमातिशाहः। आप्यायमानो अमृताय सोमदिविस्रवागुस्युत्तमानि दिश्वाम् दधिक्रावुन्नो अकारिसञ्जिष्णो रस्वस्य भाजिनः सुरभिनोमकाकृत्प्रण आयोगुंसितारिषतु। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितोत्पुनात् वच्चद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतं हिमिक्षरे घृतमस्य योनिर्घृते श्रितो घृतमवस्य धामा अनुस्वदमावहमादयस्व स्वाहा कृतं ऋषवक्षि हव्यम् अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ हिरण्यवर्णासुस्य पावकायासु जातकस्यपोयास्विन्द्रः अग्नीया गर्भं ददिरे विरूपास्तान आपस्य गुस्योणा भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यञ्जनानां मधुश्च्युतस्सुषयो या पावकास्तान आपस्य गुस्योणा भवन्तु यासा आन् देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्धन्ति शुक्रास्तान आपस्य गुस्योणा भवन्तु
शिवेन मा चक्षुषा पश्यतापस्य वया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्निगुं रप्सुसदोः वेवो मयि वर्चो बलमोजो निदत्ताम् मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्तोषदीः मधुनक्तमुतो शशि मधुमत्पार्थिवगुं व्रजः मदध्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्घावो भवन्तु नः यन्मधुनो मदव्यं परमन्नाद्यं वीर्यं तेनाहं मधुनो मदव्येन परमेनान्नाद्येन वीर्येण परमोऽन्नाधो मदव्योऽसानीं तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वादुपवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः ताः शर्करा अभवन्त शर्करा नागुं शर्करत्वं वज्रो वै शर्करा पशुरग्निर्यच्चक्राभिरग्निं परिमिनोति वज्रेणैवास्मै पशून् परिगृह्णाति तस्माद्वज्रेण पशवः परिगृहीतास्तस्मास्तेयानस्तेयसो नोपहरते त्रिसप्ताभिः पशुकामस्य परुमिनुयातु तानस्य वा शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अभ्यः सम्भूतममृतं प्रजासु तस्संवरन्नुत्तरतो निदायाम् अतिप्रयच्छन्दुरितिन्तरेयम् ॐ ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो याः पलिनीर्या अपला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम् असः ॐ गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामयोपह्वये श्रियं योपां पुष्पं वेधां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति आयनेते परायणे दूर्वारोहन्तु पुष्पिणीः रथाश्च पुण्डरीकानि समुद्रस्य गृहायिमे तस्सुवर्णगुं हिरण्यमभवतु तस्सुवर्णस्य हिरण्यस्य जन्म य एव गुं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवोरुद्धरीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिचः वीरान्मानो रुद्रभामितो वदीर्हविस्मन्तो नमसा विधेमते काण्डात् काण्डा प्ररोहन्ति परुषः परुषः परीं एवानो दूर्वे प्रतनुसहस्रेण शतेन च त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु स्वाध्वीं त्वा स्वाधुना तीव्रान् अमृताममृतेन मधुमतीं मधुमताम् ॐ सहिरत्नानि दासुषे सुवता सुवाति सविता भगः तं भागं चित्रमीमहे ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो अदितिर्देवा गन्धर्वा मनुष्या पितरोऽसुरास्ते शागुं सर्वभूतानां माता मेदनी महती मही सावित्री गायत्री जगद्गुर्वी पृथ्वी बहुला विश्वा भूता कतमा काया सा सत्येति मृतेति वसिष्ठः आपो इष्टामयो भुवस्तानवोर्जे दधातनां महेरनाय चक्षुषे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमावो यस्य क्षयाय जन्वदा आपो जनयदाचनः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप् छन्दः सङ्घर्षणमूर्त्यस्वरूपो योऽसावादित्यः परमृदुं
स रुद्रो देवतां परमपुरुषस्य रुद्रो देवतां नमः शिवायेति बीजं शिवतराये शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदा शिवप्रसासिद्ध्यद्दे अभिषेके विनियोगः ॐ नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्य नमः मयोभवे च दर्शपूर्णमासात्मने तज्जनेभ्य नमः नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्य नमः मयस्कराय च निरुडवसुन्दात्मने अनामिकाभ्य नमः नमः शङ्कराय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्य नमः शिवतराय च सर्वकत्वात्मने करतलकरपृष्ठाभ्य नमः नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः मयोभवे च दर्शपूर्णमासात्मने शिरसे स्वाहा नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषटु मयस्कराय च निरुडभसबन्धात्मने कवचायहं नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटु शिवतराय च सर्वकर्त्वात्मने अस्त्राय पटु ॐ भूर्भुवः सुवरोमिति दिग्बन्धः आपातरणवस्तलान्तभुवनब्रह्माण्डमाविस्फुरतु ज्योतिस्फाटिकलिङ्गमौलिलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतलोकमीशमनसन् रुद्रानुवाकाञ्जपन् ध्यायेधिप्ससिद्धये ध्रुवपदं विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितमृषा भासमाना भुजङ्गैः कण्ठे कालाः कपर्धाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रक्षा रुद्राक्षमाला सल्लित उपसा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटविभुवा न प्रयच्छन्तु सौख्यं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ गणानां त्वा गणपतिगुम्भवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविश्रीदसाधनम् ॐ श्रीमहागणाधिपतये नमः शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे स्थिरञ्च मे लयश्च मृतञ्च मे यक्षमञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैषः शिवतमा शिवं बभूवते धनुः शिवाचरव्याय तव तयानो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरीशन्ताभिषाकशीः यामिषुं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतु अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषकु अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणवुत बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुं खेडयेमहे असव्यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च दन्वनस्त्ववयोरात्रियोर्ध्यां याश्च ते हस्तैषवपराता भगवो वपाम् अवतत्यदनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्याणां मुखा शिवो नः सुमना भवां विज्यं धनुक्कपर्धिनो विशल्यो भाणवागुम् उताम् अनेसन्नस्ये शव आभुरस्य निसङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजां नमस्ते अस्त्वायुधाय नातताय धृष्णवे उवाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः
अथो यशस्तवारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्कनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने एस्तेनानां पतये नमो नमो निषङ्गिन श्रुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूणां पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमः सृकाभिभ्यो जिगागुं सद्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्यो दन्वाविभ्यश्च वो नमो नम आतन्वान्येभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्चद्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्यो जग्रद्भ्यश्च वो नमो नमस्तिष्ठद्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम गुणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गुस्सेभ्यो गुस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्यो धन्वकृद्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नम आसवे साजिराय च नमः शीघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुसेनाय च सुरथाय च नमः सूराय च वभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च
नमो निषङ्घिनेशेषु धिमते नमस्तेक्ष्णे सवेचायुधिने च नमः स्वायुधाय च सुधन्वने नमस्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैसन्थाय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसध्याय च नमोपगुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पतेर्घ्रन्नेललोहितां येषां पुरुषाणाम् येषां पशूनां माभिर्मा रोमो येषां किञ्चन ममतु या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृतजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिं यदा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जे पिता तदस्यामत वृद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्रीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते घोघ्नबुधपूरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यदासिनः शर्म यच्चद्विवरः स्तुहि श्रुतं घट्टसदैयुवानं मृगन्नभेममुपहन्तु मुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मीडुष्टमशिवतमसि वो नः सुमना भवां परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुं हेतयोर्नमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीना मुखाकृतिं सहस्राणि सहस्रशो ये रुद्रा अरिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासिति कण्ठा सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु तस्मिन् जला नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकाशक्कवर्धिनः ये अन्नेषु विद्यन्ति पात्रेषु पिबतो जनानो ये पधां पतिरक्षय ऐलवृदा युव्युतः ये तेद्दानि प्रचरन्तु सुकावन्तो निषङ्घिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये अन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिश्वस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीशिर्दशो दीशिर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टि तं वो जम्बे ददामि
त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुस्तु हि यस्विषुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमो ओभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववे एषजोयगुं शिवाभिमर्शिनः एते सहस्रमयितुं पास्या मृत्योमत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वैजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसिरुद्ध्रोमा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः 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 ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः दुम्नैर्वाजे विराहतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे सित्तञ्च व आदीतञ्च मे वाक्च मे मनश्च मे शिक्षुश्च मे श्रोतञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे ष्टानि च मे परोगुंसु च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे अम्भश्च मे जयमा च मे वैमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे ध्रागुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तिशश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणं च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भौषश्च मे सुगञ्च मे सुपदञ्च मरुद्धञ्च मरुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे दुधश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे निमित्तञ्च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे शुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं मे मधु च मे सग्दिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे जैत्रञ्च मे उद्विद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे कूयवाश्च मे नञ्च मे कुच मे व्रेहयश्च मे यवाश्च मे आशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे पिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रिपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे वीरुदश्च मे ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहस्पतिश्च मे इन्दश्च मे मित्रश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्ठा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे शनौ च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षं च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे अगुंसश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च पागुंसश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आसनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृदुग्रहाश्च मे दिग्राह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सरस्वतश्च मे पौष्णश्च मे पार्त्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्ण्याश्च मे सुसश्च मे शवसाश्च मे ग्रावाणश्च मे सुरोचुप्रवाश्च मे दिशवणे च मे ध्रोणकलशश्च मे वायुव्यानि च मे पूतवृश्च मे आदवनीयश्च मे आग्नेहेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सतश्च मे पुरोडाश्च मे पशिताश्च मे वृतश्च मे स्वगाकारश्च मे
अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे शमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुरयोदिश्च मे यज्ञेन कल्पन्तामृक्च मे साम च मे स्तोमश्च मे युजुश्च मे दीक्षा च मे तपश्च मृतं च मे व्रतं च मे होरात्रयोः दृष्ट्या बृहद्रतं च दे च मे यज्ञेन कल्पेताम् गर्भाच्च मे वस्सा च मे त्रयविच्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविच्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यविही च मे पष्टवाच्च मे पष्टौही च मुक्षा च मे वसा च मृषवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञक्लवतां प्राणो यज्ञनक्लवतामपानो यज्ञनक्लवतां यानो यज्ञक्लवतां चक्षुर् यज्ञक्लवतागस्रोत्रै यज्ञक्लवतां मनो यज्ञक्लवतां वा यज्ञक्लवतामात्मा यज्ञक्लवता यज्ञो यज्ञेन कल्पताम् एका च मे तस्सच्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुर्दश मेष्ठौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्ठाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेष्ठाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च शुभश्च मूर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्तामधानि सुगुंस सद्विश्वे देवाः सोक्तवाच पृथ्वीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येयभ्यस्तं मा देवाम् अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहां ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषाणहम् अस्य पूर्वां व्रतमध्याम् हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामयोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसः कीर्तिश्च मनिनाशः प्रादुर्भूतस्मितास्तेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् मे गृहातु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीशिनीम् ईश्वरेघुं सर्वभूतानां तामियोपह्वये श्रियम् मनसकममाकूतिं वाचः सत्यमसीमहीं पशूनागुमृपमण्यस्य मयि श्रेयतामिजहां कर्दमेन प्रजाभूता मयि सम्भवकर्धमां श्रियं वासज मे कुले मातरं पद्ममालिनीम् आपश्रुयन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासज मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहाम् आर्द्रां यक्करणीं यष्टिं सुवर्णां ह्यवमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावहाम् ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीर्वच्चस्वमायुष्यमारोग्यमावीदात् होमानं महीयते धान्यं धनं पशुं भौपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्तिः शान्तिः शान्तिः
ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भुविं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदयत्पुरुषः पादोऽस्येह भवात्मनः ततो विश्वं यक्रामतो शासनानसने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्म यध्मस्य रद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञरे छन्दागुं च जज्ञरे तस्मात् यजुस्तस्मादजायताम् तस्मादस्वा अजायन्ताम् एके शोभयादतः गावो हजज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य अद्वैस्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता प्रस्ताद्यमुदा जहाराम् चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतपृथिव्यैर्साच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्चैयोरावृणीमहे गातुयज्ञायां गातुयज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु वेहजं शन्नो अस्त्वद्विपदे चञ्चतुष्पदे ॐ शान्तिः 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 ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथिवी बहुलानवृर्वी भवातोकायतनयाय चय्योः विश्वानिनो दुर्गः जातवेदस्यन्दुर्ननावा दुरितातिपरिशीं
अग्ने अत्रिवन्मनसा गृणाणोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमास्ततस्तातु स नः परुषदतिदुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमेढ्यो अध्वरेषु सनाच्च होता नव्यस्य सस्यें स्वाञ्च आग्ने तनुवं पिप्रयस्व समभ्यं च सौभगमायजस्व गोभिरजुष्टमयुजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि सम्भसानो वैष्णवीन् लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु ॐ शान्तिः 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमो ओषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ नमो वाचे या चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुद्यासुकुं शिवामदस्तान् जुष्टान् देवेभ्यः सर्वमेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगतो शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापाणौ मृत्योर्मापातं प्राणापाणौ मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु ॐ शान्तिः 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 ॐ चन्नो वातपवता मातरिश्वासन्नस्तपत सूर्यः अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिदीयतां शमुषा नो व्यच्युतशमादित्य उदेतु नः शिवानस्यन्तमा भव सुमृडीका सरस्वतीं शिवानस्यन्तमा भव सुमृडीका सरस्वतीं माते व्योमसन्दृशीं यडायै वास्त्व शिवास्तु मध्वा आस्तु मन्तो भूयास्मा वास्तो ओश्चित्मह्य वास्तु स भूयाद्यो ओस्मान् द्वेष्टियं च वयं दिस्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मा प्रतिष्ठाया आश्चित्मह्य प्रतिष्ठस्स भूयाद्यो ओस्मान् द्वेष्टियं च वयं द्विस्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे द्वायुमौ वातौ वात आसिन्दोरापरावतः दक्षं मे अन्य आवातु पराण्यो वातु यद्रपः यददो वातते गृहे मृतस्य निदिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजं ततो नो मह आवह वात आवातु भेषजं शम्भोर्मयो भूर्णो हृदे प्रण आयोगुं शितार्षतो यन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुस्सा स्वः सह यन्मे अस्ति तेनां भो प्रपद्ये भुव प्रपद्ये सुव प्रपद्ये भूर्भुवः सुव प्रपद्ये वायुं प्रपद्येन आत्तान् देवतां प्रपद्ये स्मानमाकलं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अंतरिक्षं उर्वन्तरं बृहदग्नय पर्वतास्य वातस्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणाप्राणो मृत्योर्मापातं प्राणापाणौ मामाहाशिष्टं मयि मेधां मयि प्रजां मय्यग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्ता मदितिस्यन्धु पृथिवीवदध्योः कयानश्चित्र आभुवधूती सदा वृतः सखा कयासि चिष्ठया वृतां कष्ट्वा सत्यो मदानां मगुं हिष्टो मस्सदन्धसः दृढाचिदारुजे वसु
अभीषुनः सखीनाम विताहिरितॄणां शतं भवास्योतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेदार्षयो नाधमानाः अपद्वान्तमूर्णिः पोर्द्यचक्षुर्ममग्ध्यस्मान्निदये बद्धान् शन्नो देवीरभिष्ठय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः ईशाना वार्याणां क्षयन्ते सर्षणीनाम् आपो याचामि भेषजम् सुमित्रान आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियञ्च वयं दिस्मः आपो यष्ठामयो भुवस्तानवूर्जे दधातनां महेरणाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गममवो यस्य क्षयाय जिन्वधाम् आपो जनयधाचनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुशुगुं शमयतु अन्तरिक्षगुं शान्तं तद्वाहिना शान्तं तन्मे शान्तगुं शुचुगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचुगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तर्दिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिं चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिर्जाः शान्तिरस्वः शान्तिं पुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तया हगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः येह श्रेश्च ह्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाग्यश्रेश्च ह्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषो दोषदीनागुं रसेनोत्पद्यन्यसुष्मेणोदस्तामृतागुम् अनुं तच्चक्षुर्देवहितं पुरस्ताच्चक्रमुच्छरतु पश्येम शरदस्यतं जीवेम शरदस्यतं नन्दाम शरदस्यतं मोदाम शरदस्यतं भवाम शरदस्यतगुं शृणवाम शरदस्यतं प्रभ्रवाम शरदस्यतमजीतास्याम शरदस्यतं ज्योत्स सूर्यं दृशे यवुदगान्महतोर्णवाद्विभ्राजमानः शरीरस्य मध्याः समावृषभो लोक्षिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनीस्तो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा मही धारितमेने नमहदन्तरिक्षं दिवं धाधार पृथिवीगुं स देवां यदहं वेद तदहं धारयानि मामद्वेदो दिविस्रसतु मेधामनीषे मा विशतागुं समीची भूतस्य भव्यस्यावरुद्ध्यै सर्वमायुरयानि आभिर्गेर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदास्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अतते स्यामां ब्रह्म प्रावादिस्म तन्नो माहासीतु ॐ शान्तिः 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 ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुर्दणञ्च ॐ शान्तिः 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 ॐ तच्चैयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं चन्नो अस्तु द्विपदे चञ्चतुष्पदे ॐ शान्तिः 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 ॐ शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः
ॐ मित्रोऽसि वरुणोऽसि समहं विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि शोणामासीदां सुसदामासीदां मात्वाहि गुंसीत् मामाहि गुंसीत् निशसादधृतव्रतो वरुणः पस्त्या आस्वां साम्राज्याय सुक्रतुः देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पोष्णो अस्ताभ्याम् अश्विनोर्वैषज्येनां तेजसे ब्रह्मवक्षसायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पोष्णो अस्ताभ्यां सरस्वत्यै वैषज्येनां वीर्यायान्नाध्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पोष्णो अस्ताभ्यां इन्द्रस्येन्द्रियेणां श्रियैयससे बलायाभिषिञ्चामि अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदयां वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाजिनं सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वा सवितुः प्रसवे एस्मिनोर्बाहुभ्यां पोष्णो अस्ताभ्यागुं सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्नेस्त्वा साम्राज्येनाभिषिञ्चामि बृहस्पते एस्त्वा साम्राज्येनाभिषिञ्चामि वसवस्त्वा पुरस्तादभिषिञ्चन्तु गायत्रेण छन्दसां रुद्रास्त्वा दक्षिणतोऽभिषिञ्चन्तु त्रैष्टुभेन छन्दसाम् आदित्यास्त्वा पश्चादभिषिञ्चन्तु जागतेन छन्दसां विश्वे त्वा देवावुत्तरतोऽभिषिञ्चन्त्वानुष्टुभेन छन्दसां बृहस्पतिस्त्वोपरिष्टादभिषिञ्चन्तु पाङ्क्तेन छन्दसाम् इमागुं रुद्राय स्थिरधन्वने गिरः क्षिप्रेशवे देवाय स्वधाम्ने अषाढाय सहमानाय मीडुषे तिग्मायुधाय भरता शृणोतनां त्वा दत्तेऽभि रुद्रशन्तमेभिः शतगुं हिमा अशीय भेषजेभिः व्यस्मद्वेषो वितरं व्यगुं हहः व्यमीवाक्चातयस्वाभिषूषीः अर्हन् बिभर्षिमाणस्तोके आते पितर्मरुतागुं सुम्नमेतु मानः सूर्यस सन्दृशो युयोधाहम् अभिनो वीरो अर्वतिक्षमेतां प्रजाये महिरुद्रप्रजाभिः ये वा भभ्रो वृषभशेकितानां यथा देवनहृणीशेन हगुंसीं हावनस्रूर्णो रुद्रे हबोधीं बृहद्वदेम विददे सुवीराः परिणो रुद्रस्य हेतुस्तु हि श्रुतं मीडुष्टमार्हन् बिभर्षीं त्वमग्ने रुद्र आवो राजानम् तमुस्तु हि यस्विसुसुदन् वायों स्वस्य क्षयति भेषजस्यां यक्ष्वा महेशौ मनसाय रुद्रन्नमो ओभिर्देवमस्रन्धुवस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववे एष जोयगुं शिवाभिमर्शनः एते सहस्रमयितुं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वैजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः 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 ॐ वामदेवाय नमः स्नानं समर्पयामि स्नानान्तरं शुद्ध आचमनीयं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः गन्धं समर्पयामि कलवितरणाय नमः अक्षतं समर्पयामि बलवितरणाय नमः पुष्पं समर्पयामि ॐ भवाय देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतये देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महते देवाय नमः भवस्य देवस्य पत्न्यै नमः सर्वस्य देवस्य पत्न्यै नमः ईशानस्य देवस्य पत्न्यै नमः पशुपतेर्देवस्य पत्न्यै नमः रुद्रस्य देवस्य पत्न्यै नमः उग्रस्य देवस्य पत्न्यै नमः भीमस्य देवस्य पत्न्यै नमः महतो देवस्य पत्न्यै नमः आवाहदेवेभ्यः सर्वेभ्यो देवेभ्यो नमः नानाविधपरिमलपत्रपुष्पं समर्पयामि बलाय नमः धूमाघ्रापयामि बलप्रमदनाय नमः दीपं दर्शयामि ॐ उद्दीप्यस जातवेदोपघ्नं निर्वृतिं मम पशुगुश्च मह्यमावहं जीवनं च दिशो दिशां
धूरसि दूर्वदूर्वन्तं दूर्वतयोऽस्मान् धूर्वति तं दूर्वयं वयं दूर्वामस्त्वं देवानामसि ॐ हिरण्यपात्रं मधो पूर्णं दधाति मदव्योसानीति एकदा ब्रह्मण उपहरति एकदैव यजमान आयुस्तेजो ददाति धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि सर्वभूतदमनाय नमः नैवेद्यं ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं त्वारुतेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ॐ परब्रह्मणे नमः मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसि उत्तरापोषं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ताम्बूलं समर्पयामि ताम्बूलश्रवणानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ नर्यप्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जनिष्यमाणाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रसमन्नमिहायुषे अदब्धायोऽसीततनो अविषन्नपितुं कृणु शग्गुस्य पशून्मे गोपाय द्विपदो ये चतुष्पदः अष्टाचपाश्च इहाग्ने ये चैकशपा आसुगाः सप्रदशपां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् अहे बुध्नयमन्त्रं मे गोपाय यमुषयस्त्रैविदा विदुः वृषः सामानि युजुगुंसि सा हि श्रीरमृतासताम् ॐ साङ्ग्रहण्येष्ट्या यजते इमां जनतागुं सङ्गृह्णानीति द्वादशारत्नीरसना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ग्वैमुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदस्वमेधः समृद्ध्यै ॐ अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविलासं जुहोतनां यस्य भान्तिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविते दधातु ॐ यदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीक्षयन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि त्वष्टा नक्षत्रमभ्येति चित्रां सबगुं ससयुवतिगुं रोचमानां निवेशयन्नमृतान्मत्तागुश्चां रूपाणि पिगुंसन् भुवनानि विश्वां तन्नः त्वष्टा तदु चित्राभिषष्टां तन्नक्षत्रं भूरिदाहस्तु मह्यं तन्न प्रजां वीरवतीगुं सनोतु गोभिर्नो अश्वैः समनक्तु यज्ञं प्रजापते रोहिणी वेतु पत्नी विश्वरूपा बृहती चित्रभानुः सा नो यज्ञस्य सुविते ददातु यदा जीवेम शरदः वीराः रोहिणी देव्युदघात् पुरस्तात् विश्वारूपाणि प्रतिमोधमानां प्रजापतिगुं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् ॐ पुनर्नो देविर्यस्पृणोतु पुनर्वसूनः पुनरेताय यज्ञं पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः एवान देविदितिरनर्वां विश्वस्य वर्त्री जगतः प्रतिष्ठां पुनर्वसु हविषा वर्धयन्ति प्रियं देवानामप्येतु पादः मानो हिगुंसेज्जातवेदो गामस्वं पुरुषं जगतु अभिभ्रदग्न आगहि श्रियामा परिपातयां सम्राजं च विराजं शाभिश्रीर्याचनो गृहे लक्ष्मीरासस्य या मुखे तया मासगुं सुजामसि
कर्पूरमङ्गलनीराजनं समर्पयामि नीराजनान्तरं शुद्ध आचमनीयं समर्पयामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् पादारविन्दयोः वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि ॐ पदे पदे सर्वतमोनिकृन्तनं पदे पदे सर्वशुभप्रदायकं प्रदक्षिणं भक्तियुतेन चेतसा करोमि मृत्युञ्जय रक्ष रक्ष माम् आत्मप्रदक्षिणनमस्कारान् समर्पयामि ॐ पुनः पूजां करिष्ये पूजान्ते छत्रं धारयामि चामराभ्यां वीचयामि ॐ सोमो वा एतस्य राज्यमाधत्ते यो राजासन् राज्यो वा सोमेन यजते देवसुवामेतानि हविगुंसि भवन्ति एतावन्तो वै देवानाहुंसवाः त एवास्मै सवान् प्रयच्छन्ति तयेनं पुनः सुवन्ते राज्यायां देवसु राजा भवति चामराभ्यां वीचयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि अश्वानारोहयामि गजानारोहयामि वृषभानारोहयामि समस्तराजोपचार देवोपचार शक्त्योपचार भक्त्योपचार पूजां समर्पयामि साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेश्चगुं राज्यं महाराज्यमाधिपत्यम् ॐ अग्निमीले पुरोहितयज्ञस्य देवमृत्विजम् ओतारं रत्नदातारम् ॐ ईशोत्वोर्जेत्वा वायवस्तोपायवस्तदेवो वः सवितार्पार्पयतु श्रेष्ठतमाय कर्मण आप्यायद्वमग्नियाम् देवभागमोर्जस्वते प्रजस्वते प्रजावतीरणमीवाम् अयक्ष्मामावस्तेन ईशतमागसगुंसो रुद्रस्य हेतिः परिणो वृणक्तु ध्रुवाम् अस्मिन् गोपतौ स्यात बह्वीर्यजमानस्य पशून् पाहि ॐ अग्न आयाहि वेतये गृणानो हव्यदातये निहोतासस्य बर्हिषि ॐ शन्नो देवीरविष्ठय आपो भवन्तु पीतये शय्योरविस्रवन्तु नः यस्य स्मृत्या च नामोक्त्या तपःपूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे महेश्वरं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरं यत्पूजितं मया देव परिपूर्णं तदस्तु ते सर्वमयी देवी सर्वं देवीमयं जगतुम् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम् ॐ आत्मात्मं गिरिजामतिः सहचरा प्राणा शरीरं गृहं पूजाते विषयोपभोगचना निद्रा समाधिस्थितिः सञ्चारप्रदयो प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचरणकृतं वा कर्म वाक्कायजं वा श्रवणनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत्क्षमस्व शिव शिव करुणाब्दे श्रीमहादेव शम्भो वागर्धाय सम्पृक्तो वागर्तपतिपत्तये जगतपितरो वन्दे पार्वती परमेश्वरौ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः स्वमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतपर्जन्यपृथ्वीससारणीं देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधना सदनाः सन्तु जीवन्तु शरदां शतं सर्वे भागवताः सर्वे भक्ताः सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ॐ शान्तिः शान्तिः शान्तिः।